आद्यूरां तपोवनादिगमनं हत्वा मृक्काञ्चनं वैदैहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगणं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यूरां तपोवनादिगमनं हत्वा मृक्काञ्चनं वैदैहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगणं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यूरां तपोवनादिगमनं हत्वा मृक्काञ्चनं वैदैहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगणं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यूरां तपोवनादिगमनं हत्वा मृक्काञ्चनं वैदैहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगणं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यूरां तपोवनादिगमनं हत्वा मृक्काञ्चनं वैदैहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगणं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यूरां तपोवनादिगमनं हत्वा मृक्काञ्चनं वैदैहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगणं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यूरां तपोवनादिगमनं हत्वा मृक्काञ्चनं वैदैहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगणं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यूरां तपोवनादिगमनं हत्वा मृक्काञ्चनं वैदैहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगणं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यूरां तपोवनादिगमनं हत्वा मृक्काञ्चनं वैदैहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगणं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यूरां तपोवनादिगमनं हत्वा मृक्काञ्चनं वैदैहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगणं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यूरां तपोवनादिगमनं हत्वा मृक्काञ्चनं वैदैहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगणं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यूरां तपोवनादिगमनं हत्वा मृक्काञ्चनं वैदैहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगणं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यूरां तपोवनादिगमनं हत्वा मृक्काञ्चनं वैदैहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगणं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यूरां तपोवनादिगमनं हत्वा मृक्काञ्चनं वैदैहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगणं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यूरां तपोवनादिगमनं हत्वा मृक्काञ्चनं वैदैहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगणं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यूरां तपोवनादिगमनं हत्वा मृक्काञ्चनं वैदैहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगणं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यूरां तपोवनादिगमनं हत्वा मृक्काञ्चनं वैदैहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगणं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यूरां तपोवनादिगमनं हत्वा मृक्काञ्चनं वैदैहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगणं समुद्रतरणं लङ्कापुरीदहनं
पश्चात् रावण कुंभकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिधनं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिधनं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावण कुंभकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिधनं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावण कुंभकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिधनं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावण कुंभकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिधनं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावण कुंभकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिधनं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावण कुंभकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिधनं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावण कुंभकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिधनं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावण कुंभकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिधनं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावण कुंभकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिधनं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावण कुंभकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिधनं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावण कुंभकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिधनं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावण कुंभकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिधनं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावण कुंभकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिधनं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावण कुंभकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिधनं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावण कुंभकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिधनं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावण कुंभकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिधनं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावण कुंभकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिधनं
समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं
वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्।
आद्यूरां तपोवनादिगमनं हत्वा मृक्काञ्चनं वैदैहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यूरां तपोवनादिगमनं हत्वा मृक्काञ्चनं वैदैहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यूरां तपोवनादिगमनं हत्वा मृक्काञ्चनं वैदैहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यूरां तपोवनादिगमनं हत्वा मृक्काञ्चनं वैदैहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यूरां तपोवनादिगमनं हत्वा मृक्काञ्चनं वैदैहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यूरां तपोवनादिगमनं हत्वा मृक्काञ्चनं वैदैहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यूरां तपोवनादिगमनं हत्वा मृक्काञ्चनं वैदैहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यूरां तपोवनादिगमनं हत्वा मृक्काञ्चनं वैदैहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यूरां तपोवनादिगमनं हत्वा मृक्काञ्चनं वैदैहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यूरां तपोवनादिगमनं हत्वा मृक्काञ्चनं वैदैहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यूरां तपोवनादिगमनं हत्वा मृक्काञ्चनं वैदैहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यूरां तपोवनादिगमनं हत्वा मृक्काञ्चनं वैदैहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यूरां तपोवनादिगमनं हत्वा मृक्काञ्चनं वैदैहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यूरां तपोवनादिगमनं हत्वा मृक्काञ्चनं वैदैहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यूरां तपोवनादिगमनं हत्वा मृक्काञ्चनं वैदैहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यूरां तपोवनादिगमनं हत्वा मृक्काञ्चनं वैदैहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यूरां तपोवनादिगमनं हत्वा मृक्काञ्चनं वैदैहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यूरां तपोवनादिगमनं हत्वा मृक्काञ्चनं वैदैहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिगडं समुद्रतरणं लङ्कापुरीदहनं
पश्चात् रावण कुंभकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिधनं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिधनं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावण कुंभकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिधनं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावण कुंभकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिधनं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावण कुंभकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिधनं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावण कुंभकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिधनं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावण कुंभकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिधनं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावण कुंभकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिधनं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावण कुंभकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिधनं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावण कुंभकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिधनं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावण कुंभकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिधनं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावण कुंभकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिधनं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावण कुंभकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिधनं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावण कुंभकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिधनं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावण कुंभकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिधनं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावण कुंभकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिधनं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावण कुंभकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिधनं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावण कुंभकर्णम् इत्येति रामायणम्। आद्यौ राम तपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिधनं
समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्। आद्यौ रामतपोवनादिगमनं हत्वा मृत्काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिधनं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णम् इत्येति रामायणम्।